नमस्सर्वेभ्यः। रघुवंशस्य 12 सर्गस्य अद्य 11 पाठः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। आदौ 10 श्लोकान् पठामः। पञ्चवट्यां ततो रामः शासनात् कुम्भजन्मनः अनपोढस्थितिस्तस्थौ विन्ध्याद्रिः प्रकृताविव। रावणावरजा तत्र राघवं मदनातुरा अभिपेदे निदाघार्ता व्यालीव मलयद्रुमम्। सा सीता सन्निधादेव तं वव्रे कथितान्वया अत्यारूढो हि नारीणाम् अकालज्ञो मनोभवः। कलत्रवानहं बाले कनीयान् सम्भजस्व मे इति रामो वृषस्यन्तीं वृषस्कन्धः शशासताम्। ज्येष्ठाभिगमनात् पूर्वं तेनाप्यनभिनन्दिता सा भूद्रामाश्रया भूयो नदीवो भयकूलभाक्। संरम्भं मैथिलीहासः क्षणसौम्यां निनायताम् निवातस्तिमितां वेलां चन्द्रोदय इवोदधेः। फलमस्योपहासस्य सद्यः प्राप्स्यसि पश्य माम् मृग्याः परिभवो व्याघ्र्याम् इत्यवेहि त्वया कृतम्। इत्युक्त्वा मैथिलीं भर्तुः अङ्के निविशतीं भयात् रूपं शूर्पणखानाम्नः सदृशं प्रत्यपद्यत। लक्ष्मणः प्रथमं श्रुत्वा कोकीला मञ्जुवादिनीं शिवाघोरस्वनां पश्चाद् बुबुधे विकृतेति ताम्। पर्णशालामथ क्षिप्रं विकृष्टासिः प्रविश्य सः वैरूप्यपौनरुक्त्येन भीषणां तामयोजयत्। पूर्वस्मिन् वर्गे अस्माभिः अत्र विद्यमानः प्रथमः श्लोकः दृष्टः। तत्र अगस्त्यमुनेः आज्ञामनुसृत्य पञ्चवट्यां रामः निवसनं प्रारभत इति तस्य आशयः आसीत्। इदानीम् अग्रिमात् श्लोकात् आरभ्य रामायणस्य मुख्या कथा इत्युक्ते इदानीं शूर्पणखायाः अत्र प्रवेशः भवति। लक्ष्मणः शूर्पणखायाः नासिकां कर्णं च छिनत्ति कर्तयति। इयं कथा अस्मात् श्लोकात् आरभ्यते। रघुवंशस्य 12 सर्गस्य 32 श्लोकः। रावणावरजा तत्र राघवं मदनातुरा अभिपेदे निदाघार्ता व्यालीव मलयद्रुमम्। अत्र रावणस्य अनुजा इत्युक्ते शूर्पणखा कथं रामं प्रति आकृष्टा जाता इत्यस्य वर्णनं कृतम् अस्ति। पदच्छेदं पश्यामः। रावण अवरजा तत्र राघवं मदनातुरा अभिपेदे निदाघ आर्ता समस्तपदमस्ति व्याली इव मलयद्रुमम्। किं क्रियापदम्? अभिपेदे प्राप्तवान् समीपं गतवान् अभ्यपद्यत इति आशयः। अस्य श्लोकस्य सन्दर्भेण प्राप्तवती समीपं गतवती अभि उपसर्गपूर्वकः पदधातु तस्य लिट् लकारस्य प्रथमपुरुष एकवचनं। का अभिपेदे? तत्र प्रथमः शब्दः रावणावरजा, नाट् रावणवरजा, रावणावरजा, रावणस्य अवरजा। अवरजा इत्युक्ते अवरे इत्युक्ते अनन्तरम् अजायत, बोर्न लेटर, बोर्न आफ्टरवर्ड्स, अनुजा इति अर्थः। अवरे अजायत इति अवरजा, तत्र ड इति प्रत्ययः अस्ति, अनन्तरं स्त्रीत्वस्य निर्देशार्थं टाप् इति प्रत्ययः। रावणस्य अवरजा इत्युक्ते रावणस्य कनिष्ठस्वसा, रावणस्य कनिष्ठ भगिनी। सा कीदृशी इयं रावणावरजा? मदनातुरा रावणावरजा। शूर्पणखायाः वर्णनं मदनातुरा इति कृतमस्ति। कामपीडिता, मदनेन आतुरा, मदनः इत्युक्ते कामः, कामवासना, आतुरः इत्युक्ते पीडितः, व्याधिग्रस्तः। एतादृशी
कामपीडिता शूर्पणखा अभिपेदे इत्युक्ते प्राप्तवती। कम अभिपेदे, कस्य समीपं गतवती? राघवम्, अत्रैव शब्दः अस्ति। शूर्पणखा रामस्य इत्युक्ते राघवस्य समीपं गतवती। राघव इति शब्दः अत्र रामस्य निर्देशार्थं प्रयुक्तः अस्ति। रघु इति शब्दात् अण् प्रत्यये कृते राघव इति सिद्ध्यति। शूर्पणखा रामम् अभिपेदे, रामस्य समीपे गतवती इति आशयः। एतादृशी रावणावरजा राघवं कीदृशम् अभिपेदे? इदानीं कालिदासेन उपमा एका दत्ता अस्ति। How did she approach Rama? A very beautiful upama given by Kalidasa in the second line. Nidagharta vyali malayadrumam iva. Nidagharta, ushnena vyakula, extremely tired of heat. Tadrushi vyali sarpini, a snake when it is extremely tired with the heat goes in the search of a sandalwood tree. Chandana vrukshasya samipe शीतलता अस्ति, अतः उष्णेन व्याकुला सर्पिणी चंदन वृक्षस्य समीपे यथा गच्छति तथैव शूर्पणखा रामस्य समीपे गतवती. What a beautiful उपमा. निदाघार्ता, निदाघेन आर्ता. निदाघः इत्युक्ते ग्रीष्म ऋतुः, तापः, स्वेदः, उष्णता. तेन आर्ता इत्युक्ते पीडिता, त्रस्ता, तप्ता. का निदाघार्ता? शूर्पणखा इति न, व्याली. He is giving the upama of a snake. Vyali, Sarpini, Bhujangi. What a precise upama has been given. Sarpini has Visha in her. Shurpanakha also has a kind of Visha in her. So Malayadrumam, Malayasya Drumaha, Malayadrumaha, Tam Malayadrumam Prati Sa Sarpini Gachati. Malaya iti kaschana parvatah asti. The speciality of Malaya Parvata is that there are many Chandana Vrukshas. Some of you might have also studied that Subhashitam, Malaye Bhilla Purandari Chandana Taru Vindhanameva Kuruti, and so on. So the Malaya Parvata is well known for all the sandalwood trees. Ataha Malayasya Drumaha, Malaya Drumaha ityukte Chandana Vrukshaha iti atra arthaha svikriyate. Chandana Vrukshaha शीतलतां ददाति, अतः ग्रीष्म ऋतौ उष्णेन तप्ता सर्पिणी चन्दनवृक्षस्य आश्रयं स्वीकरोति. किमर्थम्? अनेन तस्याः तापः न्यूनी भवति. तथैव कामपीडिता, कामेन पीडिता शूर्पणखा. सी द मैपिंग. उष्णतया तप्ता सर्पिणी, कामेन पीडिता शूर्पणखा. चन्दनवृक्षस्य रामस्य आश्रयं स्वीकर्तुं रामस्य समीपे गतवती इति अस्य श्लोकस्य आशयः. सरलः श्लोकः अस्ति. तत्र इत्युक्ते पञ्चवट्यां मदनातुरा रावणावरजा राघवम् अभिपेदे. And then everything else is upama. निदाघार्ता व्याली मलयद्रुमम् इव अभिपेदे. कः अर्थः? यथा निदाघार्ता व्याली मलयद्रुमम् अभिपद्यते तथैव मदनातुरा रावणावरजा राघवम् अभिपेदे. अर्थं पश्यामः. पञ्चवट्यां कामपीडिता रावणस्वसा तथैव रामस्य समीपं जगाम यथा ग्रीष्म ऋतुना त्रस्ता सर्पिणी शीतलतां प्राप्तुं चन्दनवृक्षस्य आश्रयं स्वीकरोति. पुस्तके दत्तः अर्थः. पञ्चवट्यां शूर्पणखा नाम राक्षसी कामार्ता यथा ग्रीष्म संतापिता भुजंगी चन्दनद्रुमं वृणोति तथैव रामम् अविन्दत इति अत्र अस्य श्लोकस्य आशयः. रघुवंशस्य 12 सर्गस्य 33 श्लोकः. सा सीता सन्निधा देव तं वव्रे कथितान्वया अत्यारूढो हि नारीणाम् अकालज्ञो मनोभवः. पुनरेकवारं. प्रथमायां पङ्क्तौ कथा अस्ति.
द्वितीयायां पङ्क्तौ प्रतिभा अस्ति। पश्यामः। सा सीता सन्निधात् एव तं वव्रे कथित अन्वया। वव्रे, she married or told that I am going to marry. अत्यारूढः हि नारीणाम् अकालज्ञः मनोभवः। पश्यामः क्रियापदं वव्रे, अवृणोत्। वव्रे इति धातोः वस्तुतः अर्थः अस्ति पतिरूपेण स्वीकृतवती, बट इन दिस पर्टिकुलर कॉन्टेक्स्ट विवाहस्य विषये उक्तवती इति आशयः। वृय वरणे इति धातुः तस्य लिट् लकारस्य प्रथमपुरुषस्य एकवचनं। का वव्रे? सा इत्युक्ते रावणावरजा इत्युक्ते शूर्पणखा। शूर्पणखा पतिरूपेण स्वीकृतवती। कीदृशी शूर्पणखा? तत्र अन्यः एकः शब्दः अस्ति प्रथमायाम् एव, कथितान्वया। शूर्पणखायाः वर्णनं कथं कृतमस्ति? कथितान्वया। कथितः अन्वयः यया सा। कथितः इत्युक्ते उक्तः, वर्णितः, प्रकटितः, निर्दिष्टः, प्रोक्तः। अन्वयः इत्युक्ते वंशः, द lineage, the family history. This word many of you might have come across in the very beginning first sarga of Raghuvamsha. Raghunam anvayam vakshe tanuvag vibhavopi san. So anvaya ityukte family history. अतः स्वस्य परिचयः तया दत्तः, स्वस्य वंशस्य वर्णनं तया कृतं। शूर्पणखा रामस्य समीपं गत्वा स्वस्य परिचयं दत्वा इत्युक्ते वंशस्य वर्णनं कृत्वा अहं त्वां पतिरूपेण स्वीकरोमि इति अवदत्। कीदृशः वंशः? अहं पुलस्त्यवंशजा अस्मि, अतः त्वया सह विवाह कर्तुं योग्या अस्मि। So I hail from a great family and therefore I am eligible to marry you. अहं पुलस्त्यवंशजा अस्मि, त्वया सह विवाहं कर्तुं योग्या अस्मि इति सा अवदत्। नो चेत् इति उक्त्वा सा तं पतिरूपेण स्व्यकरोत्। कदा सा एतादृशं वव्रे? सीता सन्निधौ एव। सन्निधिः इत्युक्ते सामीप्यम्, उपस्थितिः, सन्निधानं, सन्निकर्षः, क्लोज्नेस। सो सीता वाज राइट देयर। शूर्पणखा सीतायाः उपस्थितौ एव, सीतायाः सम्मुखे एव, सीतायाः सन्निधाने एव रामं विवाहस्य विषये उक्तवती इति शूर्पणखायाः वर्णनम् अत्र कालिदासेन कृतम् अस्ति। And then he gives a very beautiful phrase. He generalizes this behavior by giving a very peculiar observation. He says, Narinam atyarudhaha manobhavaha akaladnyaha. Nari ityukte stri. Atyarudhaha ityukte अतिशयेन प्रवृद्धः, extremely intense. निश्चयम् आरूढ़ः, uncontrolled, beyond the limit, अनियंत्रितः. मनोभवः इत्युक्ते कामवासना, ज्वरः, कंदर्पः, लस्ट। नारीणाम् अत्यारूढ़ः मनोभवः इत्युक्ते uncontrolled lust of the ladies. मनसि भवः इति मनोभवः इत्युक्ते कामज्वरः। मनसि विद्यमाना तीव्रा कामेच्छा, मनसः कामपीडिता स्थितिः इति आशयः। कीदृशः अयं मनोभवः वर्तते? अकालज्ञः, न कालज्ञः। कालं न जानाति, समयं न जानाति। तत्र क इति प्रत्ययः अस्ति। कालं जानाति इति कालज्ञः, just like शास्त्रज्ञः, गणितज्ञः and so on. न जानाति इति अकालज्ञः। स्त्रीणाम् अतिप्रवृद्धः कामज्वरः समयं न जानाति इत्युक्ते उचितस्य अवसरस्य प्रतीक्षां न कर्तुं शक्नोति, नैव करोति इति आशयः। किमर्थम् एतादृशम् अत्र कालिदासेन उक्तम्? Understand this reasoning. Even if she wanted to go and ask Rama about the marriage, talking like that in front of Sita is obviously the worst time. So रामस्य समीपे सीता यदा विद्यते तस्मिन् काले रामेण सह स्वस्य विवाहस्य वार्ता न करणीया इति सामान्य ज्ञानमस्ति।
अनन्तरं रामः एकाकी यदा भविष्यति तदा तेन सह अयं विषयः वक्तुं प्रायेण उचितः। परन्तु कामेन पीडिता शूर्पणखा तादृशं नैव चिन्तयितुम् अशक्नोत्, सा प्रतीक्षां नैव अकरोत्। कामार्ताः स्त्रियः उचितस्य अवसरस्य प्रतीक्षां नैव कर्तुं शक्नुवन्ति इति अत्र कालिदासेन आशयः उक्तः अस्ति। अन्वयं पश्यामः। कथितान्वया सा इत्युक्ते शूर्पणखा, कथितान्वया सा सीतासन्निधौ एव तं वव्रे। नारीणाम् अत्यारूढः मनोभवः अकालज्ञः एव। स्वस्य वंशस्य परिचयं दत्वा शूर्पणखा सीतायाः उपस्थितौ एव रामम् अहं त्वां पतिरूपेण स्वीकरोमि इति अवोचत्। नारीणाम् अनियन्त्रितः कामज्वरः अवसरं नैव जानाति। शूर्पणखा स्ववंशख्यातिं स्वयमेव कीर्तयन्ती सीतायाः समीपे एव रामं वृतवती। पुस्तके दत्तः अर्थः इदं स्वाभाविकमेव। Understand how beautifully your book puts it. Idam means what? This particular behavior. नारीणाम् अनियन्त्रितः कामज्वरः अवसरं न जानाति इति स्वाभाविकमेव. This is embedded in the स्वभाव is what the book is saying. स्त्रीणां हि अतिप्रवृद्धः कामः समयज्ञताम् इत्युक्ते समयज्ञानं लोपयति इति अस्य श्लोकस्य आशयः। रघुवंशस्य 12 सर्गस्य 34 श्लोकः। कलत्रवानहं बाले कनीयान् सम्भजस्व मे इति रामो वृषस्यन्तीं वृषस्कन्धः शशासताम्। इदानीं रामः शूर्पणखां वदति। किं वदति? I am married, go and ask my brother. पश्यामः। कलत्रवान् अहं बाले कनीयान् सम्भजस्व मे. Very simple to understand. इति रामः वृषस्यन्तीं वृषस्कन्धः शशासताम्. किं क्रियापदं? शशास, आज्ञप्तवान्, आज्ञां दत्तवान्, आदेशं दत्तवान्, आदिष्टवान् इति आशयः। शास इति धातोः लिट् लकारस्य प्रथमपुरुष एकवचनं शशास। कः शशास? वृषस्कन्धः रामः। रामः इत्युक्ते दशरथनन्दनः वृषस्कन्धः, वृषस्य स्कन्धौ इव स्कन्धौ अस्य सः। उपमान पूर्वपद बहुव्रीहिः, just like गजस्य आननम् इव आननम्. In the same way वृषस्य स्कन्धौ इव स्कन्धौ अस्य इत्युक्ते महाभुजः। वृषः इत्युक्ते अनडवान्, बलीवर्दः, वृषभः, तस्य स्कन्धः शोल्डर, भुजशीरः. Now Rama is being called Vrishaskandha over here for a very specific reason, that Kalidasa wants to bring an anuprasa in this particular shloka. He wants to match it with the word Vrishasyanti. The word Vrisha in Vrishasyanti has a completely different meaning than the word Vrisha in Vrishaskandha. Vrishaskandha इत्यस्मिन् शब्दे वृष इति शब्दस्य कः अर्थः? वृषभः, बलीवर्दः, अनडवान्, बुल् इति अर्थः अस्ति। इदानीं वृषस्यन्ति इति शब्दं पश्यामः। सः वृषस्कन्धः कं शशास? तां वृषस्यन्तीं शशास। रामः वृषस्यन्तीम् आज्ञां दत्तवान्। वृषस्यन्ति अमरकोशे अस्य शब्दस्य अर्थः दीयते। वृषस्यन्ति तु कामुकी, मैथुनेच्छावती कामुकी इति वृषस्यन्ति इति शब्दस्य अर्थः। अत्र वृषः इति शब्दस्य अर्थः अस्ति नरः, पुरुषः, स्पर्म्स, शुक्रलः, पुरुषार्थः. So two different meanings, you can find both of them in the kosha, and Kalidasa has very beautifully used two instances of the word vrusha with different meanings. In one meaning, Vrishabha,
he uses the word vrusha in vrushaskandha. In the other meaning, shukrala, sperms, he uses the word vrusha in vrushasyanti. अत्र वृषस्यन्ति इति शब्दस्य कथं सिद्धि भवति तत् पश्यामः. There is a little bit of grammar involved over here. We start by saying वृषम आत्म प्रीत्यै इच्छति. वृषम इत्युक्ते नरम और शुक्रलम, आत्म प्रीत्यै टू प्लीज herself. मैथुनाय शुक्रलम नरम वा इच्छति इत्यस्मिन् अर्थे. So the vritti is वृषम आत्म प्रीत्यै इच्छति इत्यस्मिन् अर्थे वृष इति प्रातिपदिकात् सुपः आत्मन क्यच इति सूत्रेण क्यच इति प्रत्ययः क्रियते. This is one of the 12 sanadhi pratyayas. On applying this kyacha pratyaya to the word vrusha, full vrusha, not half, full vrusha plus kyacha, you get the final verb called vrushasya. Vrushasya iti nutanah dhatuh asti. Ayam atideshika dhatuh. Then you can make all its lakara forms. So vrushasyati ityukte shurpanakha maithunaya shukralam ichchati. And then what the shloka uses is the shatru pratyayanta rupam. Vrushasya iti dhatoh shatru pratyay krute vrushasyat stritve vrushasyanti ityukte maithunartham ramam ichchati sa asit. So vrushasyanti shurpanakha इत्युक्ते सा शूर्पणखा या मैथुनाय रामम इच्छति आसीत् तादृशीं शूर्पणखां रामः इत्युक्ते वृषस्कन्धः आज्ञप्तवान् शशास. किं शशास? And then the first line is fully the dialogue. कलत्रवान् अहं बाले कनीयांसं भजस्व मे. हे बाले अहम कलत्रवान अस्मि. मे इत्युक्ते मम कनीयांसं भजस्व. Very simple. हे बाले कलत्रवान इत्युक्ते married, विवाहितः. कलत्रम अस्य अस्ति. कलत्र इत्युक्ते पत्नी. कलत्रम अस्य अस्ति, सः कलत्रवान. अहम कलत्रवान अस्मि हे बाले. अतः मम कनीयांसम इत्युक्ते अनुजम, कनिष्ठ बंधुम. कनीयस इति प्रातिपदिकम. कनीयान, कनीयांसौ, कनीयांसः, कनीयांसम इति द्वितीया एकवचनम. कनीयस इत्यत्र ईयसुन इति प्रत्ययः अस्ति. So some of you might be aware of iyasun and ishthan pratyayas, very similar to tarap and tamap, used for comparison. द्वयोः अतिशयेन इत्यस्मिन् अर्थे तरप प्रत्ययः नो चेत् इयसुन प्रत्ययः प्रयुज्यते. So द्वयोः अतिशयेन अल्पः, the younger of the two. द्वयोः अतिशयेन लघुः, द्वयोः अतिशयेन युवा. इत्येतेषु सर्वेषु अर्थेषु युवन इति शब्दात् ईयसुन इति प्रत्ययः कृते कनीयस इति शब्दः सिद्ध्यति. So कनीयस इत्युक्ते अनुजः, the one who is younger in the age. Tam kaniyansam bhajasva. You request him. Tam prarthayasva, sevasva. तस्य सेवां कुरु, तस्य प्रार्थनां कुरु. विवाहस्य विषये तं प्रति गत्वा पृच्छां करू इति अत्र आशयः. भज इति धातोः लोट् लकारस्य इदं मध्यमपुरुषैकवचनम्. अतः रामः शूर्पणखां किमुक्तवान्? हे बालिके, अहं विवाहितः अस्मि. त्वं मम अनुजस्य सेवां कुरु इत्युक्ते तं विवाहस्य विषये पृच्छ. अन्वयं पश्यामः. वृषस्कन्धः रामः तां वृषस्यन्तीं बाले अहं कलत्रवान् मे कनीयांसं भजस्व इति शशास. महाबाहुः रामः कामपीडितां शूर्पणखाम् अवदत्, हे कन्ये, अहं विवाहितः अस्मि. त्वं मम अनुजस्य लक्ष्मणस्य सेवां कुरु. पुस्तके दत्तः अर्थः. आत्मानं कामयन्तीं शूर्पणखां प्रति रामः अब्रवीत्, बाले अहं स द्वितीयः.
स द्वितीयः, द्वितीयया सह, द्वितीया इत्युक्ते पत्नी, द्वितीयया सह विद्यमानः स द्वितीयः, मदनुजः लक्ष्मणः तु अद्वितीयः। यस्य द्वितीया नास्ति सः अद्वितीयः इत्युक्ते यस्य पत्नी नास्ति, अत्र पत्नी नास्ति, ततः तमेव गच्छ इति। रघुवंशस्य 12 सर्गस्य 35 श्लोकः। ज्येष्ठाभिगमनात् पूर्वं तेनाप्यनभिनन्दिता सा भूद्रामाश्रया भूयो नदीवो भयकूलभाक्. Very beautiful upama given over here. So essentially लक्ष्मणः अपि वदति अहं त्वया सह विवाहं न करोमि इति आशयः, परन्तु किमर्थं विवाहं न करोमि इत्यस्य कारणं यद् लक्ष्मणेन दत्तं बहु रोचकमस्ति, तदेव अत्र अस्मिन् श्लोके कालिदासेन स्पष्टीक्रियते। ज्येष्ठ अभिगमनात् पूर्वं तेन अपि अनभिनन्दिता सा अभूत् राम आश्रया भूयः नदी इव उभयकूलभाक्. It is not kula, it is kulabhak. Kula, rasva, means family. Kula, dirgha, means bank of a river. We'll see how that maps in this entire shloka. Sarva prathamam kriyapadam sa abhoot. Abhoot ityukte abhavat. भू इति धातुः लुङ्गलकारस्य इदं रूपमस्ति। सा अभवत्. का अभवत्? शूर्पणखा अभवत्। इदानीं कीदृशी शूर्पणखा? अनभिनन्दिता। अत्र अस्ति अनभिनन्दिता। अनभिनन्दिता इत्युक्ते अनङ्गीकृता, अस्वीकृता, न अभिनन्दिता। अभिनन्दिता इत्युक्ते प्रशंसा कृता, स्वीकृता, अङ्गीकृता, परन्तु सा अनभिनन्दिता आसीत्, सा अनङ्गीकृता आसीत्, सा अस्वीकृता आसीत्। केन अस्वीकृता आसीत्? तेन अपि। तेन इत्युक्ते लक्ष्मणेन। लक्ष्मणं प्रति गच्छ इति रामः उक्तवान्। तदनन्तरं सा लक्ष्मणं प्रति गतवती, परन्तु लक्ष्मणेन अपि सा अस्वीकृता आसीत्। रामेण अस्वीकृता सा रामस्य आज्ञाम् अनुसृत्य लक्ष्मणस्य समीपे जगाम, परन्तु लक्ष्मणः अपि तस्याः स्वीकारं न अकरोत्। किमर्थं लक्ष्मणेन तस्याः स्वीकारः न कृतः? पूर्वं ज्येष्ठाभिगमनात्. Lakshmana said, I am not your first choice. You went to Rama first. Only when Rama rejected, you came to me. Therefore, I will not marry you. What a beautiful thought. Purvam ityukte adau, prarambhe. Jyeshthabhigamanam ityukte jyeshthe abhigamanam. Jyeshtha ityukte Ramaha agrajaha. Abhigamanam ityukte upaгаmanam, samipe gamanam, to advance, to approach to somebody. Lakshmanam prati agamanat purvam शूर्पणखायाः ज्येष्ठस्य समीपे यद् गमनम् आसीत् इत्युक्ते शूर्पणखया ज्येष्ठस्य समीपे यद् गमनं कृतं तद् गमनं ज्येष्ठाभिगमनम् इति नाम्ना अत्र निर्दिष्टम् अस्ति। सा इत्युक्ते शूर्पणखा आदौ रामं विवाहस्य विषये पृष्टवती, अतः लक्ष्मणेन सा अनङ्गीकृता, लक्ष्मणेन सा अस्वीकृता आसीत्. The next point is a Vyakarana Vishesha, but you don't need to worry about it at the moment. Now, यदा रामेण अनङ्गीकृता सा लक्ष्मणं प्रति गतवती, पुनः लक्ष्मणेन अनङ्गीकृता, तर्हि सा किं कृतवती इति चेत् भूयः इत्युक्ते पुनः Ramashraya, she went back again or tried to go back again to Rama. Ramaha ashrayaha yasyaha iti Ramashraya, Ramaha adharaha. Lakshmanen asvikrutayam satyam Shurpanakha पुनः रामस्य एव आश्रयं स्वीकर्तुं तत्सकाशे अगच्छत् इति आशयः। अतः सा प्रथमं रामं प्रति अगच्छत्,
रामेण अनंगीकृतायां सत्यां लक्ष्मणं प्रति सा जगाम पुनः लक्ष्मणेन अनंगीकृतायां सत्यां, like a ping pong ball moves from one place to another, सा पुनः रामं प्रति जगाम. And how does Kalidasa describe it? Out of this world. He says, etadrishi shurpanakha abhoot. The kriyapadam is abhoot. We have not seen anything with this kriyapada yet. So kim abhoot? Ubhayakula nadi iva abhoot. A river which is bounded or restricted by its two banks, and the water of the river continuously hits one bank and then gets reflected or gets thrown back, pushed back, goes to the other bank, hits there and comes back. In the same way, Rama and Lakshmana were like the two banks, and Shurpanakha was the river flowing in between. One bank was pushing it to the other bank and other bank was pushing it to the first bank. So ubhaya kula bhag. Ubhaya ityukte dve, kula ityukte tiram. Ubhaya kulam ityukte ubhayam kulam. The word ubhaya is always in the ekvachana or bahuvachana. Dvivachanasya rupani na santi. You cannot say ubhaye kule. You have to say ubhayam kulam ityukte dve api tire, dve api kule iti ashayah. उभयकूलं भजति, उभयकूलं सेवते इति उभयकूलभाक् द्वे अपि तीरे सेवते. कः अर्थः? So there are two meanings taken out from this. नद्याः जलं द्वयोः अपि तीरयोः विद्यमानान् ग्रामान् सेवते. So Shurpanakha was trying to please both of them, Rama on one side and Lakshmana on another side. So that's one meaning. And the second meaning is both of them were pushing her towards each other. प्रत्येकस्मिन् तीरे वेगेन आघातं कृत्वा ततः पुनः प्रत्यागम्य तत् जलम् अपरस्मिन् तीरे आहन्ति. आहन्ति इति लट् लकारस्य प्रथमपुरुषस्य एकवचनं, हन्ति हतः घ्नन्ति. Jalam ahanti ityukte hits the bank of the river. Aparasmin tire ahanti tatah api punah paravartitah sat prathamam tiram pratiyati. Tathaiva Ramam Lakshmanam cha sevamana sa paryayena tabhyam parasparam pratipreshita gamanaagamanam kurvati तीरद्वयगामिनी नदी सदृशी जाता इति आशयः. What a beautiful upama. Let's see अन्वयः. पूर्वं ज्येष्ठाभिगमनात् तेन अपि अनभिनन्दिता, तेन इत्युक्ते लक्ष्मणेन, तेन अपि अनभिनन्दिता भूयः रामाश्रया सा उभयकूलभाक् नदी इव अभूत्. अत्र आगमनात् पूर्वं त्वं रामं विवाहस्य विषये अपृच्छः, अतः अहं त्वां स्वीकर्तुं न शक्नोमि इति उक्त्वा लक्ष्मणेन अस्वीकृता. अतः पुनः रामस्य आश्रयार्थं गता सा शूर्पणखा गमनागमनं कुर्वत्याः नद्याः सदृशी अभवत्. पुस्तके दत्तः अर्थः. पूर्वं रामाभिगमनम् एव हेतुं कृत्वा लक्ष्मणः शूर्पणखां नाङ्गीचकार. पुनः सा राक्षसी रामम् एव अभिजगाम. एवं सा रामात् लक्ष्मणं प्रति अथ तस्मात् रामं प्रति यातायाताभ्यां पर्यायेण उभयकूलगामिनी नदी इव अभूत् इति आशयः. रघुवंशस्य 12 सर्गस्य 36 श्लोकः. संरम्भं मैथिलीहासः क्षणसौम्यां निनायतां निवातस्तीमितां वेलां चन्द्रोदय इवोदधेः. Now by looking at Shurpanakha being bounced from Rama to Lakshmana and Lakshmana to Rama, Sita laughed at her, and then the entire Ramayana started. Samrambham Maithilihasah Kshanasaummyam Ninayatam Nivatasthimitam Velam Chandrodayaha Iva Udadehe.
one of the yet out of the world upamas given by Kalidasa over here. Kim kriyapadam? Ninaya. Anayat iti arthaha. Kaha anayat? Maithili hasaha. Maithilyaha hasaha. Maithili hasaha. Sitayaha hasyam. मैथिली इति शब्दस्य व्युत्पत्ति द्वयम् अस्माभिः पूर्वस्मिन्नेव वर्गे दृष्टमस्ति. हासः इत्युक्ते हसनक्रिया. रामलक्ष्मणाभ्यां परस्परं प्रति प्रेष्यमाणां शूर्पणखां दृष्ट्वा सीता तां प्रति अहसत् इति श्लोके नास्ति, इति कथावस्तु अस्माभिः अत्र ज्ञेया. एतादृशः सीतायाः हासः अनयत्. Now, what is anayat? It is not physically carrying anybody. That laugh of Sita took the anger of Shurpanakha to the next level. Iti atra ashayah asti. Maithili hasaha kam ninaya Shurpanakham ninaya. Kidrishi Shurpanakha Kshana Saumya Shurpanakha. Ksanamatram Saumya. Now she was a Rakshasi, she had a horrible Vesha or appearance, but because she wanted to please, she wanted to attract Rama and Lakshmana, she was in a form of a very beautiful lady. Atah Ksanamatram Saumya. Kshanaha ityukte samayasya alpaha amshaha, 4 or 5 minutes. Tadrisham samayam yavat sa manohari रूपं स्वीकृत्य तत्र आसीत्. सा सुन्दररूपेण तत्र उपस्थिता आसीत्. स्वस्य उग्रं रूपं त्यक्त्वा किञ्चित् कालं यावत् सुन्दरं मनोरमं रूपं तया धृतम् आसीत्. तादृशी क्षणसौम्या शूर्पणखा सीतायाः हासं दृष्ट्वा क्रुद्धा जाता. इत्युक्ते the laugh of Sita took the Shurpanakha on the road of Krodha. Iti artha. Kshana saumyam Shurpanakham Maithili hasaha samrambham ninaya. Samrambha ityukte krodhaha vikshobhaha सम उपसर्ग पूर्वकः रभ इति धातोः घञ् प्रत्ययः सीतायाः हास्यं दृष्ट्वा शूर्पणखा क्रुद्धा जाता इति आशयः. अतः क्षणसौम्यां तां मैथिली हासः संरम्भम् इत्युक्ते क्रुद्धतां निनाय क्रोधं निनाय इति अर्थः. इति प्रथमायां पंक्तौ कथाभागः अस्ति. इदानीं द्वितीयायां पंक्तौ एका उपमा कालिदासेन दीयते. क्षणसौम्यां शूर्पणखां मैथिली हासः कथं संरम्भं निनाय उदधेः निवातस्तीमितां वेलां चन्द्रोदयः इव. A calm, quiet sea which does not have any waves because there is no wind. That's the initial state. And suddenly moon rises, and because of the moon, the tides start coming, and the sea immediately becomes agitated. How is that transformation? Tathaiva Shurpanakha Maithili hasaha samrambham ninaya. Udadhehe. Udadhihi ityukte samudraha. Vela. Vela doesn't mean timing. Vela ityukte samudrasya tarangah. Udadhehe vela. Kidrushi iyam vela? Nivatastimita vela. Nivatena stimita. Nivata ityukte lack of wind. Vata shunyata. Nivruttaha vataha iti nivataha. Pradi tatpurushah. Yasyam sthitau vayuhu na vahati. So it's completely calm. There are no visible tides. Tadvishi sthitihi ityukte nivata. Stimita ityukte achanchala, nischala. The water does not move. Ataha vata shunyataya stimita. Vata shunyataya nischalam jatam jalam. नोचेत निश्चलः जातः समुद्रः. स्तीमित इति शब्दस्य मुख्यः अर्थः अस्ति आर्द्रः.
क्लिन्न, परन्तु मेदिनीकोशे तत्र अचञ्चल इति अर्थः अपि दीयते, अतः अचञ्चलः स्थिरः इति अपि स्तीमित इति शब्दस्य अर्थः अस्माभिः स्वीक्रियते। अतः उदधेः निवातस्तीमिता वेला इत्युक्ते वायोः अभावेन समुद्रस्य स्थिरः जातः तरङ्गः। एतादृशः तरङ्गः कदा पुनः उद्भवति? चन्द्रोदये। चन्द्रस्य उदयः, उदयः इत्युक्ते आगमनम्, उपस्थितिः, चन्द्रः इत्युक्ते चन्द्रमाः, शशिः, इन्दुः, सुधांशुः, निशापतिः, कलानिधिः, चन्द्रस्य उदयः, चन्द्रोदयः, एतादृशः चन्द्रोदयः उदधेः इत्युक्ते समुद्रस्य, निवातस्तीमितां वेलाम् इत्युक्ते शान्तं तरङ्गं, संरम्भं नयति, क्रोधं प्रति नयति, इट एजिटेट्स दैट सी शोइंग ऑल इट्स तरंग। अतः समुद्रस्य स्थिरः तरङ्गः चन्द्रोदयेन क्रुद्धः भवति, चन्द्रस्य उदयेन समुद्रे विशालाः तरङ्गाः उत्पद्यन्ते इति आशयः। इत्युक्ते किम्? यस्मिन् समुद्रे वायोः अभावेन स्थिराः तरङ्गाः सन्ति, तत्र चन्द्रः स्वस्य गुरुत्वाकर्षणेन विशालान् तरङ्गान् उत्पादयति। सः तान् तरङ्गान् यथा उत्पादयति, तथैव शूर्पणखायाः मनसि सीतायाः हास्यं क्रोधम् अजनयत्। So how is the comparison? सीतायाः हास्यं शीतलम् अस्ति, चन्द्रः शीतलः, अतः चन्द्रोदय सदृशं शीतलं सीतायाः हास्यं, शूर्पणखायाः क्रोधः वेलां सदृशः इति अत्र कालिदासेन उपमा दीयते। मैथिलीहासः क्षणसौम्यां ताम् इत्युक्ते शूर्पणखाम्, उदधेः निवातस्तीमितां वेलां चन्द्रोदयः इव संरम्भं निनाय. So samrambham ninaya is common across the Chandrodaya and the Maithili Hasa. Maithili Hasaha samrambham ninaya yatha Chandrodayaha samrambham nayati. अर्थः यथा वातशून्य समये निश्चले समुद्रे चन्द्रस्य उदयेन विशालाः तरङ्गाः उत्पद्यन्ते, तथैव रामलक्ष्मणौ आकर्षयितुम् इच्छति, अतः कानिचन क्षणानि यावत् रमणीयं रूपं धारयन्ती शूर्पणखा सीतायाः हास्येन क्रोधं प्राप्नोत्। वाताभावेन निश्चलां वेलां चन्द्रोदयः यथा क्षोभयति, तथा सीतायाः हासः क्षणमात्रं सौम्याकारां शूर्पणखां शोभयति स्म इति आशयः।